आयात्विन्द्रोऽवसा उभन्या इह स्तुतः सधमादस्तु शूरा वामृधानस्तविषीर्यस्य पूर्वीर्द्यौर्नक्षत्रमभिभूतिपुष्याल् तस्येदिहस्तवथ वृष्ण्यानि तु विद्युम्नस्य तु विराधसो नृन् यस्य क्रतुर्विदध्यो न सम्राट् साह्वान्तरुत्रो अभ्यस्ति कृष्टि आयात्विन्द्रो दिव आपृथिव्यामक्षो समुद्रादुतवा पुरीषाल् स्वर्णरादवसेनो मरुत्वान्वरावतो वा सदनादृतस्य स्थूरस्य रायो बृहतो य ईशेतमुष्टवामविदथेष्विन्द्रम् यो वायुना जयति गोमतीषु प्रधृष्णु या नयति वस्यो अच्छा उपयो नमो नमसि स्तभायन्नियर्ति वाचञ्जनयन्यजध्यै रञ्जसानः पुरुवार उक्थैरेन्द्रं गृह्णवीतसदनेषु होता धिषा यदि धिषण्यन्तः सरण्यान्थसदन्तो अद्रिमौषिजस्य गोहे आदुरोषा पास्त्यस्य होदायो नो महान् संवरणेषु अग्नि सत्रा यदीम्भार्परस्य वृष्णस्य शक्तिशुष्मस्तुवते भराय गुहा यदीमौषिजस्य गोहे प्रयध्ये प्रायसे मदाय वियद्वरांसि पर्वतस्य वृण्वे पयोभिर्जिन्वे अपाञ्जवांसि विदद्गौरस्य गवयस्य गोहे यदि वाजाय शुद्ध्यो वहन्ति भद्राते हस्ता सुकृतोतपानि प्रयन्नारास्तुवते राधा इन्द्रा का ते निषत्तिः किमु नो ममत्सि किन्नो दुदुहर्षसे दातवा एवावस्व इन्द्रः सत्यः सम्राड्ढन्नावृत्रं वरिव पूरवेगः पुरुष्टुतः क्रत्वान् शग्धिरायो भक्षीयते वसो दैव्यस्य नोष्टुत इन्द्रनो गृणान इषञ्जरित्रे नद्यो न पीपे अकारिते हरिवो ब्रह्मणप्यन्धिया स्यामरथ्यः सदा सा।